जय गुरुदत्ता दिगम्बरं भस्मसुगन्धलेपनं चक्रं त्रिशूलं डमरुं गदां च पद्मासनस्थं ऋषिदेववन्दितं दत्तात्रेयध्यानमभीष्टसिद्धिदं मूलाधारे वारि च सचतुष्के वंशं शं संवर्णविशालेषु विशालहे रक्तं वर्णं श्रीभगवतं गणनाथं दत्तात्रेयं श्रीगुरुमूर्तिं प्रणतोऽस्मि स्वादिष्ठाने षड्दलपद्मे तनुलिङ्गे बालान्तेस्तध्वर्णविशालैषु विशालहे पीतं वर्णं वाग्पतिरूपं दृहिणं तं दत्तात्रेयं श्रीगुरुमूर्तिं प्रणतोस्मि नाभौ पद्मे पत्रदशां केडफवर्णे लक्ष्मीकान्तं गरु नीलवर्णं निर्गुणरूपं निगमाक्षं दत्तात्रेयं श्रीगुरुमूर्तिं प्रणतोऽस्मि हृत्पद्मान्ते द्वादशपत्रिकटवर्णे अनाहतान्ते वृषभारूढं शिवरूपं सर्गस्थित्यां तं कूर्वाणं धवलाङ्गम् दत्तात्रेयं श्रीगुरुमूर्तिं प्रणतोऽस्मि कण्ठस्थाने चक्रविशुद्धे कमलां ते चन्द्राकारे षोडशपत्रेश्वरवर्णे मायाधीशं जीवशिवं तं भगवन्तं दत्तात्रेयं श्रीगुरुमूर्तिं प्रणतो अस्मि आज्ञाचक्रे भ्रुकुटिस्थाने द्विदलान्ते हंक्षं बीजं ज्ञानसमुद्रं गुरुमूर्तिं विद्युत्वर्णं ज्ञानमयं तं निटिलाक्षं दत्तात्रेयं श्रीगुरुमूर्तिं प्रणतोऽस्मि मूर्धिनीस्थानिवारि च पद्मे शशिबीजं शुभ्रं वर्णं पत्रसहस्रे ललनाक्ये हम्बीजाक्यं वर्णसहस्रं तुर्यां तं दत्तात्रेयं श्रीगुरुमूर्तिं प्रणतोऽस्मि चित्ते तुरिये अनहतनादे स्वानन्दे आदिक्षान्ते द्वक्षरवर्णोवर्णान्तं वेदान्तार्दं ज्ञानमयं ज्योतिषरूपं दत्तात्रेया श्रीगुरुपद्मं प्रणतोऽस्मि शान्ताकारं शेषशयनं सुरवन्द्यं कमलानाथं कोमलगात्रं कमलाक्षम् चिन्तारत्नं चिद्गनपूर्णं द्विजराजं दत्तात्रेया श्रीगुरुपद्मं प्रणतोऽस्मि ब्रह्मानन्दं ब्रह्ममुकुन्दं भगवन्तं ब्रह्मज्ञानं ज्ञानमयं तं स्वयमेव परमात्मानं ब्रह्ममुनिद्रं बसिताङ्गम् दत्तात्रेयं श्रीगुरुमूर्तिं प्रणतोऽस्मि इति श्रीमत् शङ्कराचार्यविरचितं श्रीदत्तात्रेय अष्टचक्रबीजास्तोत्रं सम्पूर्णम्